ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 23 श्लोका 10। निस्सम्भ्रमः निस्सम्भ्रमः तु अयं त्वयं त्वयम् अयाचित शापमोक्षः अयाचित शापमोक्षः त्वयमयाचित शापमोक्षः त्वयमयाचित शापमोक्षः निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः। वृत्रासुरत्वम् उपगम्य वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी निस्सम्भ्रमस्त्वमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी। भक्त्या आत्मतत्त्वकथनैः भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् भक्त्यात्मतत्त्वकथनैः समरे विचित्रम्। शत्रोः अपि भ्रमम् अपास्य गतः पदं ते शत्रोरपि भ्रममपास्य गतः पदं ते भक्त्यात्मतत्त्वकथनैः समरे विचित्रम्। शत्रोरपि भ्रममपास्य गतः पदं ते भक्त्यात्मतत्त्वकथनैः समरे विचित्रम्। शत्रोरपि भ्रममपास्य गतः पदं ते निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम्। शत्रोरपि भ्रममपास्य गतः पदं ते निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम्। शत्रोरपि भ्रममपास्य गतः पदं ते निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम्। शत्रोरपि भ्रममपास्य गतः पदं ते निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम्। शत्रोरपि भ्रममपास्य गतः पदं ते।